सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। नवमस्य दशकस्य पञ्चमः श्लोकः। शतेन परिवत्सरैर्दृढसमाधिबन्धोल्लसत्प्रबोधविशदीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्ट परितुष्टधीर्भुजगभोगभागाश्रयम्। पदच्छेदः। शतेन परिवत्सरैः दृढसमाधिबन्धोल्लसत्प्रबोधविशदीकृतः सः खलु पद्मिनीसम्भवः अदृष्टचरम् अद्भुतं तव हि रूपम् अन्तर्दृशा व्यचष्ट परितुष्टधीः भुजगभोगभागाश्रयम्। अन्वयः। सः पद्मिनीसम्भवः खलु शतेन परिवत्सरैः दृढसमाधिबन्धोल्लसत्प्रबोधविशदीकृतः परितुष्टधीः अदृष्टचरम् अद्भुतं भुजगभोगभागाश्रयं तव रूपम् अन्तर्दृशा व्यचष्ट हि। एवं तपस्थितः ब्रह्मा अन्तर्दृशा अन्वेषणे कृते तु भगवन्तं दृष्टवान्। तपसा ब्रह्मणः भगवद्दर्शनं वर्णयति। सः पूर्वोक्तः पद्मिनीसम्भवः ब्रह्मा। पद्मानि सन्ति अस्याम् इति पद्मिनी। पद्मिन्यां सम्भवः यस्य सः पद्मिनीसम्भवः खलु अयं पुराणादिप्रसिद्धिं सूचयति। सः पद्मिनीसम्भवः खलु शतेन परिवत्सरैः दिव्यसंवत्सरैः दृढसमाधिबन्धोल्लसत्प्रबोधविशदीकृतः। दृढः यः समाधेः बन्धः तेन उल्लसन् यः प्रबोधः तेन विशदीकृतः। दृढेन निश्चलेन मध्ये मध्ये अन्तरान्तर परिच्युतिरहितेन समाधेः चित्तेकाग्र्यस्य बन्धेन ग्रथनेन चित्त तद्विषययोः एकीभावलक्षणेन ग्रथनेन उल्लसता प्रादुर्भूतेन शोभमानेन प्रबोधेन प्रकृष्टेन ज्ञानेन ध्यातृध्येयध्यानभेदभावनाभावात् एकात्म्यविषयत्वं तेन ज्ञानेन विशदीकृतः। अविशदः विशदः सम्पद्यमानः कृतः विशदीकृतः अत्र च्वि प्रत्ययः। तेन ज्ञानेन अज्ञानमालिन्यास्तमये विमलः सन् कथम् एवंविधस्य भगवद्रूपस्य दर्शने अधिकारिताम् उपगतः समाधिबलेन ज्ञानं प्राप्य विमलः सन् शतेन परिवत्सरैः दृढसमाधिबन्धोल्लसत्प्रबोधविशदीकृतः। पुनः परितुष्टधीः परितुष्टा धीः बुद्धिः यस्य सः सन्तोषातिशयेन परवशः सन्तुष्टचित्तः। अग्रे ब्रह्मणा दृष्टस्य भगवद्दिव्यमङ्गलविग्रहस्य स्वरूपं वर्णयति। अदृष्टचरम् अद्भुतं भुजगभोगभागाश्रयं रूपम्। अदृष्टचरं पूर्वम् अदृष्टं दृष्टं भूतपूर्वं दृष्टचरम्। भूतपूर्वे चरट् इति चरट् न दृष्टचरम् अदृष्टचरं पूर्वं कदापि न दृष्टम् इति भावः। इतः पूर्वं महता प्रयत्नेन अपि यत् न दृष्टं तत् अदृष्टचरम्। अत एव अग्रे उच्यते अद्भुतम् इति। अद्भुतम् आश्चर्यजनकम् अत्याश्चर्यं। पुनः भुजगभोगभागाश्रयं रूपम्।
भुजगस्य अनन्तस्य भोगभागः सः आश्रयः यस्य तत् अनन्तस्य भोगः नाम शरीरं तस्य भागः तत् कल्पितल्पदेशः आश्रयः यस्य तत् तथा अनन्त शरीराश्रयम् एवं विधं तव रूपं तव भगवतः विष्णोः नारायणस्य रूपं दिव्यमङ्गलविग्रहं साक्षात् स्वरूपं पद्मिनीसम्भवः अन्तर्दृशा व्यचष्ट अन्तर्दृशा भगवता अनुगृहीतेन दिव्यचक्षुषा बाह्यचक्षुषा बहुकालं प्रयत्ने कृते अपि कस्मिन्नपि पदार्थे अदृष्टे सति तस्य पराजयात् अन्तर्दृशा व्यचष्ट व्यक्तं दृष्टवान् विपूर्वकात् चक्षि धातोः लङ्लकारे प्रथमपुरुषे एकवचनं रूपं व्यचष्ट हि अयं प्रसिद्धौ अवधारणे वा भागवते श्लोकोऽस्ति कालेन सोजः पुरुषायुषाभिप्रवृत्तयोगेन विरूढबोधः स्वयं तदन्तर्हृदयेव भातमपश्यतापश्यत यन्न पूर्वम् पुरुषायुषा कालेन शतेन संवत्सरैः अभिप्रवृत्तयोगेन योगाभ्यासेन विरूढबोधः प्राप्तबोधः सः अजः ब्रह्मा यत् पूर्वं न अपश्यत पूर्वं यत् न दृष्टवान् तत् अन्तर्हृदये हृदयमध्ये तत् स्वयम् अवभातं प्रकाशितम् अपश्यत अग्रिमः श्लोकः मृणालगौरायतशेषभोगपर्यङ्क एकं पुरुषं शयानं फणातपत्रायुतमूर्धरत्न द्विभिर्हतध्वान्तयुगान्ततोये फणातपत्रायुतमूर्धरत्न द्विभिः हत ध्वान्त हत अन्धकारयुगान्ततोये कारणजले मृणालगौरायत शेषभोगपर्यङ्के शेषभोग शेषशरीर शय्यायां शयानम् एकं पुरुषं सः पद्मिनीसम्भवः अपश्यत नारायणीय श्लोकसारं पश्यामः सः ब्रह्मा शतेन दिव्यसंवत्सरैः परिच्युतिरहितेन समाधिबलेन सञ्जात प्रकृष्टज्ञानः अत एव निर्मलचित्तः सन् सन्तुष्टमानसः पूर्वं कदापि न दृष्टम् अत एव आश्चर्यजनकम् अनन्तशायिनं भगवतः दिव्यमङ्गलविग्रहं भगवदनुग्रहलब्धेन दिव्यचक्षुषा दृष्टवान् शतेन परिवत्सरैर्दृढसमाधिबन्धोल्लसत्प्रबोधविशदीकृतः स खलु पद्मिनीसम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्टपरितुष्टधीर्भुजगभोगभागाश्रयम् ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ धन्यवादः।